द्वितीय सर्गः। नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा शखशिष्यो महामुनिः। यथावत् पूजितस्तेन देवर्षि नारदस्तदा आपृच्छैवाभ्यनुज्ञातः स जगाम विहायसं। समुहूर्तं गते तस्मिन् देवलोकं मुनिस्तदा जगाम तमसा तीरं जाह्न्व्यास्तु विदूरतः। स तु तीरं समासाद्य तमसाय मुनिस्तदा शिष्यमाह स्थितं पार्श्वे दृष्ट्वा तीर्थमकर्दमम्। अकर्दमम् इदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा न्यस्यतां कलशस्तात् दीयतां वल्कलं मम इदमेवावगाहिष्ये तमसा तीर्थम् उत्तमम्। एवमुक्तो भरद्वाजो वाल्मीकेन महात्मना प्रायच्छत मुनेस्तस्य वल्कलं नियतो गुरोः। स शिष्यहस्ताद् आदाय वल्कलं नियतेन्द्रियः चचारः पश्यंस्तत् सर्वतो विपुलं वनं। तस्याभ्यासे तु मिथुनं चरन्तमनपायिनं ददर्श भगवांस्तत्र क्रौञ्चयोश्चारुनिस्वनम्। तस्मात्तु मिथुनादेकं पुमांसं पापनिश्चयः जघान वैरनिलयो निषादस्तस्य पश्यतः तं शोणितपरीताङ्गं वेष्टमानं महीतले। भार्या तु निहतं दृष्ट्वा रुराव करुणां गिरं वियुक्ता पतिना तेन द्विजेन सहचारिणा ताम्रशीर्षेण मत्तेन पत्रिणा च हितेन वै। तथाविधं द्विजं दृष्ट्वा निषादेन निपातितं ऋषेर्धर्मात्मनस्तस्य कारुण्यं समपद्यत। ततः करुणवेदित्वाद् अधर्मोऽयमिति द्विजः निशाम्य रुदतीं क्रौञ्चीम् इदं वचनमब्रवीत्। मा निषादप्रतिष्ठां त्वम् अगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधी काममोहितम्। तस्यैवं ब्रुवतश्चिन्ता बभूव हृदि वीक्षतः शोकार्तेनास्य शकुनेः किमिदं व्याहृतं मया। चिन्तयन् स महाप्राज्ञश्चकारमतिमान्वतिं शिष्यं चैवाब्रवीद्वाक्यम् इदं स मुनिपुङ्गवः। पादबद्धोऽक्षरसमस्तन्त्रीलयसमन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु अन्यथा। शिष्यस्तु तस्य ब्रुवतो मुनेर्वाक्यमनुत्तमं प्रतिजग्राह्य सन्तुष्टस्तस्य तुष्टो भवद्गुरुः। सोऽभिषेकं ततः कृत्वा तीर्थे तस्मिन् यथाविधि तमेव चिन्तयन्नर्थम् उपावर्तत वै मुनिः। भरद्वाजस्ततः शिष्यो विनीतश्रुतवान् गुरोः कलशं पूर्णमादाय पृष्ठतोऽनुजगामः। प्रविश्याश्रमपदं शिष्येन सह धर्मवेत् उपविष्टः कथाश्चान्याश्चकार ध्यानमास्थितः। आजगाम तथो ब्रह्मा लोककर्ता स्वयं प्रभुः चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवम्। वाल्मीकिरथतं दृष्ट्वा सहसोत्थाय वाग्यतः प्राञ्जलिः प्रणतो भूत्वा तस्थौ परमविस्मितः। जयामास तं देवं पाद्यार्घ्यासनवन्दनैः प्रणम्य विधिवच्चैनं पृष्ट्वा चैवाप्यनामयम्। अथोपविश्य भगवानासने परमार्चिते वाल्मीकये च ऋषये सन्दिदे शासनं। ततः ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने
उपविष्टे तदा तस्मिन् साक्षात् लोकपितामहे तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना यस्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात् शोचन्नेव मुहुः क्रौञ्चीम् उपश्लोकमिमं पुनः जगावन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहस्य मणिपुङ्गवं श्लोक एव त्वया बद्धो नात्र कार्या विचारणा मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेयं सरस्वती रामस्य चरितं कृत्स्नं कुरु त्वं ऋषि सत्तमा धर्मात्मनो गुणवतो लोके रामस्य धीमतः वृत्तं कथय वीरस्य यथा ते नारदाच्छ्रुतं रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः रामस्य सह सौमित्रे राक्षसानां च सर्वशः वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वारहः यच्चाप्यविदितं सर्वं विदितं ते भविष्यति न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां यावत् स्थास्यन्ति गिरयः सरितस्य महीतले यावद् रामायणकथा लोकेषु प्रचरिष्यति यावद् रामायणकथा त्वत्कृता प्रचरिष्यति तावद् ऊर्ध्वमधश्च त्वं मल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत ततः शिष्यो भगवान् मुनिर्विस्मयमाययौ तस्य शिष्यास्ततः सर्वे जगुश्लोकमिमं पुनः मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः समाक्षरैश्चतुभिर्यः पादे गीतो महर्षिणा सो अनुव्याकरणाद्भूयः शोकश्लोकत्वमागतः तस्य बुद्धिरियं जाता वाल्मीकेर्भावितात्मनः कृत्स्नं रामायणं काव्यम् ईदृशैः करवाण्यहम् उदारवृत्तार्थपदैर् मनोरमैस्ततः स रामस्य चकार कीर्तिमान् समाक्षरे श्लोकशतैर्यशस्विनो यशस्करं काव्यमुदारधीर्मुनिः तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरश्च वधं निशामयध्वम् ततुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरश्च वधं निशामयध्वम् इत्यार्षे श्रीमद् रामायणे वाल्मीकये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे ब्रह्मागमनं नाम द्वितीयः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।